ओम श्री गुरुभ्यो नमः। हरिः ओम। ओम नमो भगवते वासुदेवाय। ओम श्री कृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयम् अष्टमं दशकम् प्रलयवर्णनम् जयसिद्धिप्रकारवर्णनम् च। एवं तावत् प्राकृत प्रक्षयान्ते ब्राह्मे कल्पे ह्यादिमे लब्ध जन्मा ब्रह्मा भूयस्त्वत्त एवाप्यवेदान् सृष्टिं चक्रे पूर्वकल्पोपमानाम् शोयं चतुर्युग सहस्रमितान्यहानि तावन्मिताश्चरजनीर्बहुशो निनाय निद्राद्यसौ त्वयि निलीय समं स्वसृष्टैः नैमित्तिकप्रलयमाहुरतोऽस्य रात्रिम् अश्मादृशां पुनरहर्मुखकृत्य तुल्यां सृष्टिं करोत्यनुदिनं स भवत्प्रसादात् प्राक्ब्राह्मकल्पजनुषाञ्च परायुषान्तो सुप्तप्रबोधन समास्ति तदापि सृष्टिः पञ्चाशदप्तमधुना स्ववयोधरूपम् एकं पराधमतिवृद्ध्य हि वर्तते सौ तत्रान्त्यरात्रिजनितान् कथयामि भूमन् पश्चादिनावतरणे च भवद्विलासान् दिनावसानेऽथ सरोजयोनिः सुषुप्तिकामस्त्वयि सन्निलिल्ये जगन्ति च त्वज्जठरं समीयुः तदेतमेकार्णवमास विश्वम् तवैव वेशे फणिरादिशेषे जलैकशेषे भुवने स्म शेषे आनन्दसान्द्रानुभवस्वरूपः स्वयोगनिद्रा परिमुद्रितात्मा कालाख्यशक्तिं प्रलयावसाने प्रबोधयेत्यादिशता किलादौ त्वया प्रसुप्तं परिसुप्तशक्तिव्रजेन तत्राखिलजीवधाम्ना चतुर्युगानां च सहस्रमेवं त्वयि प्रसुप्ते पुनरद्वितीये कालाख्यशक्तिः प्रथमः प्रबुद्धा प्राबोधयत्वाङ्खिल विश्वनाथ विबुध्य च त्वं जलगर्भशायिन् विलोक्य लोकानखिलान् प्रलीनान् देष्वेव सूक्ष्मात्मतया निजान्तस्थितेषु विश्वेषु तदाथ दृष्टिम् ततस्त्वदीया दयिनाभिरन्ध्रात् उदञ्चितं किञ्चन दिव्यपद्मम् नीलेन निःशेष पदार्थमाला संक्षेपरूपं मुकुलायमानम् तदेतदम्भोरुह कुट्मलन्ते कलेबरतोयपथे प्ररूढम् बहिर्निरीतं परितस्फुरद्भिः स्वधामभिद्वान्तमलन्यकृन्तत् सम्फुल्लपत्रे नितरा विचित्रे तस्मिन् भवद्वीर्यधृते सरोजे सपद्मजन्मा विधिराविरासीत् स्वयं प्रबुद्धाखिलवेदराशिः अस्मिन् परात्मन्ननुपात्मकल्पे त्वमित्थमुत्था पितपद्मयोनिः अनन्तभूमा मम रोगराशिं निरुन्धि वातालयवास विष्णो इति श्रीमन्नारायणीये प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णनं चेति अष्टमं दशकं समाप्तम् नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते अथ नवमं दशकं जगत्सृष्टिवर्णनम्
स्थितः स कमलोद्भवस्तव हि नाभिपङ्केरुहे कुतस्विदितमम्बुधावुदितमित्यनालोकयन् तदीक्षणकुतूहलात् प्रतिदिशौ विवृत्ताननः चतुर्वदनतामगात् विकसदष्टदृष्ट्यम्बुजाम् महार्णवविकूर्णितं कमलमेव तत्केवलम् विलोक्य तदुपाश्रयन् तव तनुन्त नालोकयन् क एष कमलोदरे महति निस्सहायोऽहम् कुतस्विदितमम्बुजं समजनीति चिन्तामगात् अमुष्य हि सरोरुहः किमपि कारणं सम्भवेत् इति स्म कृतनिश्चयः स खलु नालरन्ध्राध्वना स्वयोगबलविद्यया समवरूढवान् प्रौढधीः त्वदीयमतिमोहनन् न तु कलेबरन् दृष्टवान् ततः सकलनालिका विवरमार्गगो मार्गयन् प्रयश्य शतवत्सरं किमपि नैव सन्तुष्टवान् निवृत्य कमलोदरे सुखनिषन्न एकाग्रधीः समाधिबलमादधे भवदनुग्रहैकाग्रही शतेन परिवर्तरै दृढसमाधिबन्धो लसत्प्रबोध विशदीकृतः स खलु पद्मिनी सम्भवः अदृष्टचरमद्भुतं तव हि रूपमन्तदृशा व्यचष्टभरितुष्टधीर्भुजगभोगभागाश्रयम् किरीटमकुटोल्लसत्कटकहारकेयूरयुङ्मणिस्फुरितमेखलं सुपरिवीतपीताम्बरम् कलाय कुसुमप्रभं कलदलोल्लसत्कौस्तुभम् वपुस्तदयि भावये कमलजन्मने दर्शितम् श्रुतिप्रकरदर्शित प्रचुर वैभव श्रीपते हरे जय जय प्रभो पदमुपैषि दिष्ट्यादृशो कुरुष्व धियमाशु मे भुवन निर्मितौ कर्मठाम् इति द्रुहिण वर्णितः स्वगुणपं हि मां पाहि माम् लभस्व भुवनत्रयी रचन दक्षतामक्षताम् गृहाणमदनुग्रहं कुरु तपश्च भूयो विधे भवत्वखिल साधनी मयि च भक्तिरत्युत्कटेत्युदीर्य गिरमादधा मुदित चेतसौ वेधसम् शतं कृततपस्ततः स खलु दिव्य संवत्सरान् अवाप्य च तपोबलं मदिबलं च पूर्वाधिकम् उदीक्ष्य किल किम्फितं वयसि पङ्कजौ वायुना भवद्बलविजृम्भितः पवनपातसीपीतवान् तवैव कृपया पुनः सरसिजेन तेनैव सह प्रकल्प्य भुवनत्रयीं प्रववृते प्रजानिर्मितौ तथाविध कृपाभरो कुरु मरुत्पुराधीश्वर त्वमाशु परिपाहि मां गुरुतयोक्षितैरीक्षितैः इति श्रीमन्नारायणीये जगत्सृष्टिवर्णनं नाम नवमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। अथ दशमं दशकं सृष्टिवैविध्यवर्णनम् वैकुण्ठवर्धितबलोऽथ भवत्प्रसादात् अम्भोजयोनिरसृजत् किल जीवदेहान् स्थाप्नूनि भूरुगमयानि तथा तिरश्चाम् जातिं मनुष्यनिवहानपि देवभेदान् मिथ्याग्रहास्मि मतिरागविकोपभीतिः अज्ञानवृत्तिमिति पञ्चविधां सृष्ट्वा
उद्दाम तामस पदार्थ विधान धूनग तेने त्वदीय चरण स्मरणौ विशुद्ध्यै तावत् ससर्ज मनसा सनकं सनन्दं भूयः सनातन मुनिञ्च सनत्कुमारम् ते सृष्टिकर्मणि तु तेन नियुज्यमानाः त्वत्पादभक्तिरसिका जगृहुर्नवाणीं तावत् प्रकोपमुदितं प्रतिरुन्धतोऽस्य भूमध्यतो जनिमृडो भवदेकदेशः नामानि मे कुरु पदानि च हाविरिञ्चेत्यादौ रुरोध किल तेन सरुद्रनामा एकादशाौ हयतया च विभिन्न रूपं रुद्रौ विधाय दयिता वनिताश्च दत्त्वा तावन्त्यदत्त च पदानि भवत्प्रणुन्नः ब्राह प्रजाविरचनाय च सादरन्तम् रुद्राभिसृष्टभयदा कृतिरुद्रशङ्खसम्पूर्यमान् भुवनत्रयपीतचेताः मामा प्रजा सृजत पश्चर मङ्गलायेद्याचष्टतं कमलभू भवदीरितात्मा तस्यार्थ सर्गरसिकस्य मरीचिरत्रिः तत्राङ्गिराः क्रतुमुनिः पुलः पुलस्त्यः अङ्गादजायत भृगुश्च वसिष्ठदक्षौ श्रीनारदश्च भगवन् भवदङ्घ्रिदासः धर्मादिकानभिसृजन्नथ कर्दमञ्च वाणिं विधाय विधिरङ्गज सङ्कुलोऽभूत् त्वद्बोधितैः सनकदक्ष मुखैस्तनूजैः उद्बोधितश्च विरराम तमो विमुञ्चन् वेदान् पुराणनिवहान् अपि सर्वविद्याः कुर्वन् निजाननगणाश्च तुराननोऽसौ पुत्रेषु तेषु विनिधाय ससर्गवृद्धिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् जानन्नुपायमथ देहमजो विभज्य स्त्रीपुंसभावमजन्मनुतत्वधूभ्याम् ताभ्यां च मानुषकुलानि विवर्धयंस्त्वम् गोविन्दमारुतपुरेश निरुन्धिरोगान् इति श्रीमन्नारायणीये सृष्टिवैविध्यवर्णनं नाम दशमं दशकं समाप्तम् नारायणाखिलगुरो भगवन् नमस्ते नारायणाखिलगुरो भगवन् नमस्ते अथ एकादशं दशकम् शनकादीनां वैकुण्ठप्रवेशवर्णनं जय विजय शापवर्णनं हिरण्यकशिपु हिरण्याक्षोत्पत्तिवर्णनं च क्रमेण सर्गे परिवर्धमाने कदापि दिव्या सनकादयस्ते भवद्विलोकाय विकुण्ठलोकम् प्रपेदिरे मारुतमन्दिरेश मनोज्ञनैश्रेयसकाननाद्यैः अनेकवापी मणिमन्दिरैश्च अनोपमन्तं भवतो निकेतम् मुनीश्वराः प्रापुरतीतकक्ष्याः भवदिदृक्षून् भवनौ विविक्षून् त्वास्थौ जयस्तान् विजयोऽप्यरुन्धाम् तेषां च चित्ते पदमापकोपः सर्वं भवत्प्रेरणयैव भूमन् वैकुण्ठलोकानुचितप्रचेष्टौ कष्टौ युवान् दैत्यगतिं भजेतम् इति प्रशप्तो भवदाश्रयौ तौ हस्ति स्मृतिर्नोऽस्तु विधिने मतुस्तान् तदेतदाज्ञाय भवानवाप्तः
सहैव लक्ष्म्या बहिरम्बुजाक्ष खगेश्वरां समर्पितचारुबाहुः आनन्दयं स्थानभिराममूर्त्या प्रसाद्य गीर्भिस्तुवतो मुनीन्द्रान् अनन्यनाथावथ पार्षदौ तौ संरम्भयोगेन भवैस्त्रिभिर्माम् उपेतमित्यातकृपन्यगादीः त्वदीयभृत्यावथ काश्यपात्तौ सुरारिवीरावुदितौ दितौ द्वौ सन्ध्या समुत्पादनकष्टचेष्टौ यमौ च लोकस्य यमाविवान्यौ हिरण्यपूर्वः कशिपुः किलैकः परो हिरण्याक्ष इति प्रतीतः उभौ भवन्नाथमशेषलोकम् रुषाण्यरुन्धा निजवासनाण्ठौ तयोर्हिरण्याक्षमहासुरेन्द्रः रणाय धावन्ननवाप्तवैरी भवत्प्रियाक्ष्मां सलिले निमज्य चचार गर्वाद् विनदन् गदावान् ततो जलेशात् सदृशं भवन्तं निशम्य बभ्रामगवेशयं स्वाम् भक्तैकदृश्यस्य कृपानिधे त्वं निरुन्धिरोगान् मरुदालयेश इति श्रीमन्नारायणीये शनकादीना वैकुण्ठप्रवेशवर्णनं नाम जय विजय शापवर्णनं हिरण्यकशिपु हिरण्याक्षोत्पत्तिवर्णनं चेति एकादशं दशकं समाप्तम् नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते अथ द्वादशं दशकं वराहवतारवर्णनं भूम्युद्धरणवर्णनं च स्वायम्भुवो मनुरथो जनसर्गशीलः दृष्ट्वा महीमसमये सलिले निमग्नां स्रष्टारमापशरणं भवदङ्घ्रिसेवा तुष्टाशयं मुनिजनैः सह सत्यलोके कष्टं प्रजा सृजति मय्यवनिर्निमग्ना स्थानं सरोज भव कल्पय तत्प्रजानाम् इत्येवमेष कथितो मनुना स्वयंभूः अम्भोरुहाक्ष तव पादयुगौ व्यचिन्तीत् हा हा विभो जलमहन्नियपिबं पुरस्तात् अद्यापि मज्जति मही किमहं करोमि इत्थं त्वदङ्घ्रियुगलं शरणै यतोऽस्य नासापुटात् समभव शिशुकोलरूपी अङ्गुष्ठमात्रवपुरुत्पतितः पुरस्तात् भूयोत कुम्भिसदृशः समजृम्भथास्त्वम् अभ्रे तथाविधमुदीक्ष्य भवन्तमुच्चैः विस्मेरता विधिरगात् सगसूनुभिस्वैः कोसावचिन्त्य महिमा किठिरुत्थितो मे नासापुटात् किमु भवेत् जितस्य माया इत्थौ विचिन्तयति धातरि शैलमात्रः सत्यो भवन् किल जगर्जित घोरघोरम् तन्ते निनादमुपकर्ण्य जनस्तपस्थाः सत्यस्थिताश्च मुनयो नुनुवुर्भवन्तम् तत्स्तोत्रहर्षुलमनाः परिणत्य भूयः तोयाशयौ विपुलमूर्तिरवादरस्त्वम् ऊर्ध्वप्रसारि परिधूम्रविधूतरोमा प्रोत्क्षिप्त
तवालधिरवाङ्मुखघोरघोनः तूर्णप्रदीर्णजलतः परिघूर्णदक्ष्णा स्तोत्रोन्मुनीन् शिशिरयन्नवतेरिथत्वम् अन्तर्जलन् तदनु शङ्कुलनक्रचक्रम् भ्राम्यत्तिमिङ्गिलकुलम् कलुषोर्मिमालम् आविश्य भीषणरवेन रसातलस्थान् आकम्पयन् वसुमतीमगवेशयस्त्वम् दृष्ट्वा तथैत्यहतकेन रसातलान्ते सौवेशिताञ्चटिति कूटचिठिर्विभो त्वम् आपातुकानविगणय्य शुरारिखेटान् दंष्ट्राङ्कुरेण वसुधा मदधा सलीलम् अभ्युद्धरन्नथ दरान् दशनाग्रलग्नमुस्ताङ्कुराङ्कित इवाधि कपीवरात्मा उद्धूतघोरसलिला जलधेरुदञ्चन् क्रीडावरावपुरीश्वर पाहि रोगात् इति श्रीमन्नारायणीये वराहावतारवर्णनं नाम भूम्युद्धरणवर्णनं चेति 12 दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ 13 दशकम् हिरण्याक्षवधवर्णनम् हिरण्याक्षं तावत् वरदभवदन्वेषणपरम् चरन्तं सावर्ते पयसि निजजङ्घापरिमिते भवद्भक्तो गत्वा कपटपटुधीर्नारदमुनिः शनैरुचे नन्दन् तनुजमपि निन्दं स्तव बलम् समायावि विष्णुर्हरति भवदीयाौ वसुमती प्रभो कष्टं किमिदमिति तेनाभिगतितः नदन् क्वासौ क्वासाविति स मुनिना दर्शितपथः भवन्तं सम्प्राप धरनिधर मुद्यन्तमुदकात् अहो आरण्योऽयं मृग इति हसन्तं बहुतरैः दुरुक्थैर्विध्यन्तन् दितिसुतमवज्ञाय भगवन् महीन् दृष्ट्वा दंष्ट्रा शिरसि चकितां स्वेन महसा पयोधावाधाय प्रसभमुदयुक्ता मृदविदौ गतापानौ दैत्ये त्वमपि गृहीतोन्नत गतः नियुद्धे न क्रीडन् घटघटरवोद्घुष्टवियता रणालोकौत्सुक्यान् मिलति सुरसङ्खे द्रुतममुम् निरुन्ध्याः सन्ध्यातः प्रथममिति धात्रा जगदिशे गतोन्मर्ते तस्मिन् स्तव खलु गतायान् तिथिभुवः गताघाताद् भूमौ झटिति पतितायामगभोः मृतुस्मेरास्यस्त्वन्तनुजकुलनिर्मूलनचनम् महाचक्रं स्मृत्वा करभुवि दधानोरुरुचिषे ततः शूलङ्कालप्रतिमऋषिदैत्ये विसृजति त्वयि चिन्तत्येन करगलितचक्रप्रहरणात् समारुष्टो मुष्ट्या स खलु विदुधं त्वां समतनोत् कलन्माये मायास्त्वयि किल जगन्मोहनकरीः भवच्चक्रज्योतिष्कनलवनिपातेन विदुते ततो मायाचक्रे वितत घनरोषान्धमनसम्
घरिष्ठाभिर्मुष्टिप्रकृतिभिरभिघ्नन्तमसुरम् स्वपादाङ्कुष्ठेन श्रवणपदमूले निरवधिः महाकायः सोऽयं तव चरणपादप्रमथितः गलद्रक्तो वक्त्रादपतदृशिभिः श्लाघितगतिः तदा त्वामुत्तामप्रमदभरविद्योतिहृदयाः मुनीन्द्राः सान्द्राभे स्तुतिभिरनुवन्नद्वरतनुम् क्वचिच्छन्दो रोमश्वपि कुशगणचक्षुषि घृतम् चतुर्होतारोग्रौ सृगपि वदने चोदरयिडा गृहाजिह्वायान्ते परपुरुषकर्णे च समसाग विभो सोमो वीर्यौ वरदगलदेशेऽप्युपसदः मुनीन्द्रैरित्यादिस्तवनमुखरैर्मोदितमनाः महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् स्वधिष्ण्यं सम्प्राप्तः सुखरस विहारी मधुरिपो निरुन्ध्यारोगं मे सकलमपि वातालयपते इति श्रीमन्नारायणीये हिरण्याक्षवधवर्णनं नाम त्रयोदशं दशकं समाप्तम् नारायणाखिलगुरो भगवन् नमस्ते नारायणाखिलगुरो भगवन् नमस्ते अथ चतुर्दशं दशकं कपिलोपाख्यानम् तमनुस्मृततावकाङ्घ्रियुग्मः समनुः पङ्कजसम्भवाङ्गजन्मा निजमन्तरमन्तरायहीनं चरितन्ते कथयन् सुखन्निनाय समये खलु तत्र कर्तमाख्यः द्रुहिणश्चाय भवस्तदीयवाचा धृतसर्गरसो निसर्गरम्यं भगवंस्त्वामयुतं समाशिषेवे गरुडोपरि कालमेघकम्रं विलसत्केलिसरोजपाणिपद्मं हसितोल्लसिताननौ विभो त्वं वपुराविष्कुरुषेष्मकर्तमाय तुवते पुलकावृताय तस्मै मनुपुत्रीन्दयितान्न वापि पुत्रीः कपिलं च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतो भूः समनुष्यतरूपया महिष्या गुणवत्या सुतया च देवहूत्या भवदीरित नारदोपदिष्टः समगात्कर्तममागति प्रतीक्षम् मननोपहृतां च देवहूतिं तरुणीरत्नमवाप्य कर्तमोऽसौ भवदर्शन निर्वृतोऽपि तस्यां दृढशुश्रूषणया दधौ प्रसादम् स पुनस्त्वदुपासन प्रभावात् दयिता कामकृते विमाने स पुनस्त्वदुपासन प्रभावादयिता कामकृते विमाने वनिताकुलसङ्कुलो नवात्मा व्यहरद्देव पथेषु देवहूत्या शतवर्षमथ व्यतीत्य सोऽयं नवकन्या समवाप्य धन्यरूपाः वनयानसमुद्यतोऽपि कान्ताहितकृत्वज्जननोत्सुकोऽन्यवात्सीत् निजभर्तृगिरा भवन्निषेवा निरताया मथ देवहूत्या कपिलस्त्वमजा यथा जनानां
प्रथयिष्यन् परमात्मतत्त्वविद्याम् वनमेयुषि कर्दमे प्रसन्ने मत सर्वस्वमुपादिशन् जनन्यै कपिलात्मक वायुमन्दिरेश त्वरितं त्वं परिपाहि मां गतौघात् इति श्रीमन्नारायणीये कपिलोपाख्यानं नाम चतुर्दशं दशकं समाप्तम्। नारायणाखिल गुरो भगवन् नमस्ते। नारायणाखिल गुरो भगवन् नमस्ते। अथ पञ्चदशं दशकं कपिलोपदेशः। मतिरिह गुणसक्ता बन्धकृत्तेष्वसक्ता त्वमृतकृतुपरुन्धे भक्तियोगस्तु सक्तिं मगधनुगमलभ्या भक्तिरेवात्र साध्या कपिलतनुरिति त्वं देवहूत्यै न्यगादीः प्रकृतिमगधहङ्काराश्च मात्राश्च भूतान् यपि कृतपिद साक्षी पुरुषः पञ्चविंशः इति विदित विभागो मुच्यते सौ प्रकृत्या कपिलतनुरिति त्वं देवहूत्यै न्यगादीः प्रकृतिगत गुणौघैर्नाच्यते पुरुषोऽयं यदि तु सचति तस्यान् तद्गुणास्तं भजेरन् मदनुभजन तत्त्वालोचनैः साप्यपेयात् कपिलतनुरिति त्वं देवहूत्यै न्यगादीः विमलमतिरुपातैरासनाद्यैर्मदङ्गं गरुडसमधिरूढं दिव्यभूषायुधाङ्कं रुचितुलिततमालं शीलयेतानुवेलं कपिलतनुरिति त्वं देवहूत्यै न्यगादीः मम गुणगणलीला कर्णनः कीर्तनाद्यैः मयि सुरसरिदोषप्रख्यचित्तानुवृत्तिः भवति परमभक्तिः सागि मृत्योर्विजेत्री कपिलतनुरिति त्वं देवहूत्यै न्यगादीः अगग बहुलहिंसा सञ्चितार्थैः कुटुम्बं प्रतिदिनमनुपुष्णन् स्त्रीजितो बाललाली विशतिः गृहसक्तो यातनां मय्य भक्तः कपिलतनुरिति त्वं देवहूत्यै न्यगादीः युवति जठरखिन्नो जातबोधोऽप्यकाण्डे प्रसवगलितबोधः पीडयो लङ्घ्य बाल्यं पुनरपि बदमुह्यत्येव तारुण्यकाले कपिलतनुरिति त्वं देवहूत्यै न्यगादीः पितृसुरगणयाजी धार्मिको यो गृहस्थः स च निपतति काले दक्षिणाथोपगामी मयि निहितमकामं कर्म दूतः पथार्थं कपिलतनुरिति त्वं देवहूत्यै न्यगादीः इति सुविदितवेद्यान् देवके देवहूतिं कृतनुतिमनुगृह्य त्वं गतो योगिसङ्घैः विमलमतिरथासौ भक्तियोगेन मुक्ता त्वमपि जनकी विमलमतिरथासौ भक्तियोगेन मुक्ता त्वमपि जनकितार्थौ वर्तसे प्रागुदीच्याम् परम किमु बहुव्यात् त्वत्पदाम्भोज भक्तिं सकल भय विनेत्रीं सर्वकामोपनेत्रीं वदसि खलु दृढं त्वं तद्विधूयामयान्मे गुरुपवनपुरेश त्वय्युपाधत्स्व भक्तिम् इति श्रीमन्नारायणीये कपिलोपदेशं नाम
पञ्चदशं दशकं समाप्तम् नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते।